हरिः ओं केतुकवचं केतुं कराळवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं गृहेश्वरम् अध केतुकवचं चित्रवर्णस्थिरः पातु बालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गळाख्या श्रुति मे रक्तलोचना गृणुं पातु सुवर्णाभास्यबुकं सिंहकासुतः पातु कण्ठं च मे केतु स्कन्धौ पातु ग्रहाधिपाम् हस्तौ पातु सुरश्रेष्ठा कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मज्जं पातु महासुरः उरु पातु महाशीर्षो जानुनी मे अतिकोपनः पातु पादौ च मे क्रूरसर्वाङ्ग नरपिङ्गळः य इदं कवचं दिव्यं सर्वरोगनिवारकं सर्वशत्रुविनाशनं च द्राणयाध्याजयी विजयी भवेत् इति श्रीब्रह्माण्डपुराणे केतु कवचं सम्पूर्णम्।